राजवंशावताराः श्री शुद्धाद्वैत ब्रह्मवाद प्रचुर पारावारपारिणः पुष्टिमार्गीय कल्पतरोः अनल्पज्ञान गुरोः उदार कृपाद्रक्षीलस्य जीवोद्धारलीलस्य विदग्ध विदग्ध दग्ध विदुषः प्रणतपीडामुषः श्रेयः पुषः नराकृतिजुषः अशरण शरणस्य विबुधजनसेवितचरणस्य अङ्गीकृत त्रिभङ्गी वेणुरङ्गीणः सङ्गीनः श्रीचरणाटक्षेत्रे प्रकटित विग्रहविलासः महाप्रतापी सेवानुरागी संगीतकलागुणसागरः उद्धारित विपन्नः सच्चिदानन्दरूपः निजदास कृपा कटाक्ष करिष्णुः धर्ममुद्धरिष्णुः भुवनमलङ्करिष्णुः पुष्टिमार्ग विस्तारण कारणः उपदिष्ट ब्रह्म विचारणः उच्छेदित कुमति धारणः दैवी जीव शरणः कृपा सिन्धुः परम दयालुः परम कृपालुः निखिल विद्वद्विहित वन्दनः न्याय सिंहासनाधीश्वरः श्रीमद्वल्लभनन्दनः श्री विठ्ठलनाथ जी श्री गुसाई जी महाराजः विजयते तराम विजयते तराम विजयते